श्री गुरुभ्यो नमः। नमः सरस्वत्यै। वंदे संस्कृत मातरम। मम नाम पुरुषोत्तमः। अहं वर्तमाने केन्द्रीय संस्कृत विश्वविद्यालये वेदव्यास परिसरे शिक्षाशास्त्र विद्याशाखायाम् अध्यापकः अस्मि। अद्य संस्कृत गद्य पाठ योजना इति विषयम् अधिकृत्य उपस्थितः अस्मि। अस्माकं भारतीय जान परंपरायां श्रवणं मननं निदिध्यासनम् अधीति बोधाचरण प्रचारणैः आचार्यात् पादमादत्ते पादं शिष्यस्वमेधया पादं सब्रह्मचारिभ्यः पादं कालक्रमेण च। एवं प्रकारेण शिक्षणाय केचन निर्देशाः सन्ति। आधुनिकैः अपि विद्वद्भिः शिक्षणशास्त्रं निर्मितं वर्तते। तत्र हर्बर्ट महोदयस्य पंचपदी, ब्लूम महोदयस्य ब्लूम टैक्सोनॉमी इति शिक्षणशास्त्रे प्रसिद्धं वर्तते। अतः अद्य वयं सर्वेषामपि सिद्धान्तानां समन्वयपूर्वकं संस्कृत गद्य पाठयोजनायाः चिन्तनं कुर्मः। आरम्भे सामान्य प्रविष्टयः लेखनीयाः भवन्ति। सामान्य प्रविष्टयः नाम सामान्य सूचनाः। आदौ विद्यालयस्य नाम, यस्मिन् विद्यालये शिक्षणं भवति, अनन्तरं छात्राध्यापकस्य नाम, अनन्तरं कक्षा, वर्गः, कालांशः, अवधिः, छात्रसंख्या, मध्यायुः, दिनाङ्कः, दिवसः, विषयः, विधा, प्रकरणम्, अन्वितिः। एवं वयं लेखितुं शक्नुमः। ततः परं पाठ्यवस्तु लिख्यते। 35 निमेषात्मके काले यत् पाठ्यवस्तु पाठयितुं शक्यते तावान् अंशः अस्माभिः चेतव्यः भवति। ततः परम् उद्देश्यानि भवन्ति। उद्देश्यानां लेखनं करणीयम्। उद्देश्यानि द्विविधानि भवन्ति। सामान्योद्देश्यानि, विशिष्टोद्देश्यानि। सामान्योद्देश्यानि बहुकालानन्तरं प्राप्तव्यानि भवन्ति। सामान्योद्देश्येषु गद्य शिक्षण पाठयोजनायाः एवं भवितुमर्हन्ति। संस्कृत भाषायाः श्रवण भाषण पठन लेखन कौशलानां विकासः, अनन्तरं संस्कृत साहित्ये अभिरुच्युत्पादनम्। एवं प्रकारेण सामान्योद्देश्यानि वयं लेखितुं शक्नुमः। ततः परमस्ति विशिष्टोद्देश्यं। विशिष्टोद्देश्यानां लेखनं त्रिधा कर्तुं शक्नुमः। प्रथमं ज्ञानात्मकम् उद्देश्यं, द्वितीयं कौशलात्मकम् उद्देश्यं, तृतीयं भावात्मकम् उद्देश्यं। ज्ञानात्मकोद्देश्ये तत्र ज्ञानस्य विषये, बोधस्य विषये वा कठिनशब्दानां विषये लेखनीयं भवति। कौशलात्मके यानि क्लिष्टपदानि भवन्ति तेषाम् उच्चारणं, तेषां लेखनं तस्मिन् उद्देश्ये भवति। ततः परं भवति भावात्मकं। भावात्मक उद्देश्येषु अपि त्रिधा वयं विभाजनं कर्तुं शक्नुमः। प्रथममस्ति अभिरुच्यात्मकं। पाठ्यांशं पठित्वा यत्र छात्राणां रुचिः भविष्यति तद्विषये लेखनं भवति अभिरुच्यात्मके उद्देश्ये। द्वितीयमस्ति अभिप्रेरणात्मकं। गद्यं पठित्वा यत् कर्तुम् अभिप्रेरिताः भविष्यन्ति छात्राः तद्भवति अभिप्रेरणात्मकम् उद्देश्यं। तृतीयं भवति अभिवृत्त्यात्मकं उद्देश्यं। गुणान् प्रति छात्राणां सकारात्मिका अभिवृत्तिः भवतु इति अस्माकम् अध्यापकानां चिन्तनं भवति। ये दुर्गुणाः भवन्ति दुर्गुणान् प्रति छात्राणां नकारात्मिका अभिवृत्तिः भवेत्। तदर्थं वयं तत्र लेखनं कुर्मः। उदाहरणरूपेण दयां, करुणां, साहसं च प्रति छात्राणां सकारात्मका अभिवृत्तिः भविष्यति। ततः परम् आगच्छति उपकरणम्। उपकरणानां भेदद्वयमस्ति। प्रथमः भेदः अस्ति सामान्योपकरणानि, द्वितीयः भेदः अस्ति विशिष्टोपकरणानि। सामान्योपकरणानि प्रतिदिनं यानि प्रयोक्तव्यानि भवन्ति, अध्यापकस्य प्रतिदिनं सहायतां कुर्वन्ति, तानि भवन्ति सामान्योपकरणानि। तत्र श्यामपट्टः, सुधाखण्डः, मार्जनी, संकेतिका, पाठ्यपुस्तकं। विशिष्टोपकरणानि केवलं पाठविशेषे येषाम् उपकरणानां प्रयोगः विधीयते तानि उपकरणानि विशिष्टोपकरणानि भवन्ति। यथा चित्रं, प्रतिमानं, चलच्चित्रं, किञ्चित् वस्तु। एवं प्रकारेण
विशिष्टोपकरणानां लेखनं करणीयं। ततः परं पाठयोजना निर्माणकाले पूर्वज्ञानस्य क्रमः आगच्छति। कोऽपि बालकः रिक्तकर्गदः न भवति। सः यस्मिन् परिवारे यस्मिन् समाजे जन्म प्राप्नोति ततः अपि बहव्यः सूचनाः बहवः अनुभवाः तेन प्राप्यन्ते। अतः तत् ज्ञानं पूर्वज्ञानं भवति। अनन्तरं सोपानानि आगच्छन्ति। कक्षायां प्रथमं सोपानं किमस्ति? प्रथमं भवति प्रस्तावना। प्रस्तावनायां पूर्वज्ञानाधारिताः प्रश्नाः क्रियन्ते, छात्राणां जिज्ञासावर्धनं क्रियते, अन्ते च नूतनपाठेन सम्बद्धः प्रश्नः स्थाप्यते। एवं प्रकारेण विभिन्नानां शिक्षणसूत्राणां प्रयोगपूर्वकम् अस्माभिः प्रस्तावना करणीया भवति। प्रस्तावना इति सोपानानन्तरं भवति उद्देश्यकथनम्। उद्देश्यकथनं नाम पाठस्य शीर्षकलेखनम्। अद्य वयम् एतस्मिन् पाठे अमुकभावं पठिष्यामः इति घोषणा एव उद्देश्यकथनं भवति। ततः परम् आगच्छति सोपानं प्रस्तुतीकरणं। प्रस्तुतीकरणे पृष्ठाङ्कः उद्घाट्यते। भवतां पाठ्यपुस्तके एतस्मिन् पृष्ठाङ्के अयं पाठः विद्यते, भवन्तः कृपया उद्घाटयन्तु। प्रस्तुतीकरणं। ततः परं भवति आदर्शवाचनं। तत्र विरामादिचिह्नानुसारं समुचितरूपेण छात्राध्यापकः पठनं कुर्यात्। अतः आदर्शवाचनं। यतोहि आदर्शवाचनं वाचनेन श्रवणकौशलस्य विकासः भवति। भाषाशिक्षणस्य 4 कौशलानि भवन्ति: श्रवणं, भाषणं, पठनं, लेखनं। श्रवणकौशलविकासार्थम् अस्माभिः आदर्शवाचनं क्रियते। ततः परम् अनुवाचनम् इति शिक्षणसोपानम् आगच्छति। अनुवाचने केचन छात्राः निर्दिश्यन्ते पाठं पठितुं। ते अनुवाचनं कुर्वन्ति, दृष्ट्वा पुस्तकं दृष्ट्वा पाठं पठन्ति। तत्र काश्चन त्रुटयः भवन्ति। तासां त्रुटीनां निवारणं भवति त्रुटिसंशोधनम् इति सोपाने। अध्यापकः श्यामपट्टस्य सहायेन पुनः अन्येषां छात्राणां सहायतया येन छात्रेण त्रुटिः कृता विद्यते तस्य छात्रस्य त्रुटीनां निवारणं करोति। एवं प्रकारेण प्रतिकालांशे प्रायः 5-6 त्रुटीनां निवारणं भवितुमर्हति। तत्र न केवलम् उच्चारणदोषाः अपितु लेखनदोषाणामपि परिष्कारः भवेत्। त्रुटिसंशोधनानन्तरं काठिन्यनिवारणं। काठिन्यनिवारणं नाम शास्त्रे पदार्थोक्ति नाम्ना यद् सोपानमुच्यते तदेव काठिन्यनिवारणं भवति। तत्र पदानाम् अर्थाः ज्ञाप्यन्ते। तत्र विभिन्नाः प्रविधयः उपयुज्यन्ते। यथा काठिन्यनिवारणे शब्दः, अर्थः, प्रविधिः, प्रयोगः, मूल्याङ्कनम् एवं 5 कार्याणि करणीयानि भवन्ति। आरम्भे एकः कठिनशब्दः श्यामपट्टे लिख्यते। अनन्तरं कस्यचित् प्रविधेः प्रयोगं कृत्वा छात्राध्यापकः किञ्चित् वाक्यं वा विलोमं वा पर्यायपदं वा उच्चारयति। तस्य पदस्य सहायतया छात्राः स्वयमेव अनुमानं कृत्वा तस्य कठिनशब्दस्य अर्थं वदन्ति। एवं प्रकारेण कठिनशब्दस्य छात्राणां मुखादेव अर्थवाचनं करणीयं भवति। अनन्तरं सः अर्थः वस्तुतः तेन ज्ञातः अस्ति न वा, शब्द अर्थयोः पद अर्थयोः शक्तिज्ञानं सम्बन्धज्ञानं छात्राणाम् अभवत् न वा इति ज्ञातुं झटिति मूल्याङ्कनम् इत्यपि करणीयं। यथा हस्ते ग्रन्थः भवति, तत्र शब्दः लिख्यते ग्रन्थः, अनन्तरं प्रत्यक्षविधिना प्रयोगः क्रियते, अयमस्ति ग्रन्थः। अनन्तरं छात्राः पृच्छन्ते ग्रन्थशब्दस्य कः अर्थः। तत् वस्तु प्रत्यक्षरूपेण दृष्टमस्ति, अतः छात्राः दृष्ट्वा वदिष्यन्ति ग्रन्थः अस्य शब्दस्य अर्थः अस्ति पुस्तकं। तर्हि छात्राध्यापकः श्यामपट्टे ग्रन्थ इति शब्दस्य अग्रे पुस्तकम् इति लिखति। अनन्तरं कः ग्रन्थः प्रियग्रन्थः अस्ति इति प्रश्नं करोति छात्राध्यापकः। तदानीं छात्राः उत्तरं यच्छन्ति। तेन दृढं परीक्षणं भवति यत् ग्रन्थः इति पदस्य अर्थज्ञानम् अभवत्। 5-6-7 शब्दानां कठिनशब्दानां सरलीकरणं विभिन्नैः विधिभिः क्रियते। अनन्तरं प्रत्येकमपि पाठेन सम्बद्धः शब्दकोशः भवेत्। तदर्थम् अनन्तरं सोपानम् आगच्छति श्यामपट्टकार्यपर्यवेक्षणम्। एतस्मिन् सोपाने छात्राध्यापकः छात्रान् निर्दिशति। श्यामपट्टे ये शब्दाः ये अर्थाश्च लिखिताः सन्ति तेषां स्वटिप्पणीपुस्तिकायां लेखनं कुर्वन्तु। एतदनन्तरम् आगच्छति साक्षात्
अध्यापककथनम् अध्यापककथनं केन्द्रीयं सोपानं भवति। यतो हि अध्यापककथने एव येऽपि अर्थाः अवशिष्टाः सन्ति, लक्ष्यार्थाः, व्यङ्ग्यार्थाः, तात्पर्यार्थाः, येऽपि अर्थाः तस्य पाठस्य विद्यन्ते ते अर्थाः प्रकटनीयाः भवन्ति। अध्यापककथनं सरलभाषया, सहजभाषया, अध्यापकस्य स्वकीयया भाषया भवेत्, न तु पुस्तकस्थया भाषया। यतो हि तत्र लघुवाक्यैः एव छात्राणाम् उद्बोधनं करणीयं, तुलनात्मक उदाहरणैः छात्राणाम् उद्बोधनं करणीयं, छात्रसम्बद्धानाम् उदाहरणानां प्रयोगः तत्र विधेयः भवति। अस्माकं विशिष्टोद्देश्येषु अभिवृत्त्यात्मकानि यानि उद्देश्यानि सन्ति, अभिरुच्यात्मकानि यानि उद्देश्यानि सन्ति, अभिप्रेरणात्मकानि यानि उद्देश्यानि सन्ति, तेषाम् उद्देश्यानां पूर्तिः अध्यापककथनम् एव कर्तुं शक्नोति। अतः छात्रसम्बद्धानाम् उदाहरणानाम् अत्यधिकः प्रयोगः करणीयः भवति। एतदनन्तरं तर्कशक्तेः, विचारशक्तेश्च विकासार्थम् आगच्छति अग्रिमं सोपानं विचारात्मकप्रश्नाः। अस्मिन् सोपाने छात्राणां तर्कशक्तेः परीक्षणं भवति, तर्कशक्तेः वर्धनं भवति। कथं, किमर्थं, कुतः, कस्मात् कारणात्, केन प्रकारेण एवं विधाः प्रश्नाः प्रस्तोतव्याः भवन्ति। यदि छात्राः तेषां प्रश्नानां न्यूनम् उत्तरं यच्छन्ति तदानीम् अध्यापकः स्वयमेव तेषाम् उत्तराणि यच्छति। यतो हि शिक्षणं नाम केवलं सूचनानां सम्प्रेषणं नास्ति, अपि तु छात्राणां संवेगानां मार्गान्तरीकरणं विद्यते। यतो हि प्रत्येकं छात्रे संवेगाः भवन्ति, ते संवेगाः नियन्त्रिताः भवेयुः इति अस्माकम् उद्देश्यं वर्तते। ते संवेगाः नियन्त्रिताः कथं भविष्यन्ति? यस्यां दिशि समाजः इच्छति, सामाजिकरूपेण ये उत्तमाः गुणाः सन्ति, समाजस्य याः अपेक्षाः विद्यन्ते, तासाम् अपेक्षानाम् अनुगुणमेव छात्राणां व्यवहारः प्रतिपादनीयः चेत् अस्माभिः विचारात्मकप्रश्नाः करणीयाः। पुनश्च तेषाम् उत्तरं, व्यवस्थितम् उत्तरं, यस्मिन् मार्गे वयं छात्रान् नेतुम् इच्छामः तादृशम् उत्तरं छात्राध्यापकेन प्रस्तोतव्यं भवति। ततः परं मौनवाचनम् इति सोपानम् आगच्छति। यतो हि पूर्वं यद्यदपि पठितमस्ति तत् एकवारं पुनः छात्राः पश्यन्तु। ये अंशाः सन्ति ते अंशाः दृढाः भवन्तु, बोधात्मकाः अंशाः, केचन तार्किकाः अंशाः ये सन्ति ते आत्मसात् भवेयुः। तदर्थम् एतत् सोपानं मौनवाचनम् आचर्यते। मौनवाचनानन्तरम् आगच्छति पुनरावृत्तिप्रश्नाः इति सोपानं। पुनरावृत्तिप्रश्नेषु परीक्षणं क्रियते। पाठ्यांशात् के बिन्दवः अधीताः सन्ति, ये प्रमुखाः सन्ति, ये चिरस्थायिनः भवेयुः इति अध्यापकस्य कामना वर्तते, तादृशाः बिन्दवः पुनः परीक्ष्यन्ते। अतः पुनरावृत्त्यात्मकप्रश्नाः। अन्ते च गृहकार्यम् इति सोपानम् आगच्छति। चिरकालं यावत् अध्यापकस्य प्रेरणा कथं गमिष्यति, तदर्थं गृहकार्यप्रश्नाः एव। तत्र ज्ञानस्य अनुप्रयोगः, विस्तारः च भवेत्, तदर्थं गृहकार्यं दीयते। सामाजिक सहभागिता छात्राणां भवेत्। परियोजनारूपेण ते किमपि सम्बद्धं कार्यं कृत्वा, दलरूपेण कार्यं कृत्वा, नेतृत्वभावनायाः विकासः विधेयः चेत् दलरूपेण कार्यं देयम्। एवं गृहकार्यं दत्वा छात्राध्यापकः, अध्यापकः वा कक्षां त्यजेत्। धन्यवादः। एवं प्रकारेण अस्माभिः अद्य ज्ञातं वर्तते कथम् आधुनिककाले, आधुनिकशिक्षणव्यवस्थायां यत्र कालांशाः भवन्ति, अल्पः कालः अध्यापकाय मिलति, तादृशे काले संस्कृताध्यापकः संस्कृतगद्यपाठयोजनायाः माध्यमेन संस्कृतसाहित्ये रुच्युत्पादनं करोतु, पुनः छात्राणां सकारात्मकाम् अभिवृत्तिं निर्मातु। सर्वेभ्यः नमांसि। जयतु संस्कृतं, जयतु भारतम्।